हरि ओम। अथ श्रीमद्भागवते महापुराणे अष्टमस्कन्धे द्वाविंशोऽध्यायः। श्रीशुक उवाच। एवं विप्रकृतो राजन् बलिर्भागवतासुरः भिद्यमानोऽप्यभिन्नात्मा प्रत्याह विक्लमं वचः। बलिरुवाच यदुत्तमश्लोकभवन्ममेरितं वचो व्यलीकं सुरवर्य मन्यते करोम्युतं तन्न भवेत् प्रलम्बनं पदं तृतीयं कुरु शेष्णिमे निजं बिभेमिनाहं निरयात् पदच्युतो न पाशबन्धात् व्यसनात् दुरत्ययात् नैवार्थकृच्छ्रात् भवतो विनिग्रहात् असाधुवादात् भृशमुद्विजे यथा पुंसां श्लाघ्यतमं मन्ये दण्डमर्हत्तमार्पितं यं न माता पिता भ्राता सुहृदश्चादिशन्तिः त्वं नूनमसुराणां नः पारोक्ष्यः परमो गुरुः योनोनेकमदान्धानां विभ्रंशं चक्षुरादिशत् यस्मिन् वैरानुबन्धेन रूढेन विबुधेतराः बहवो लेभिरे सिद्धिं यामुहैकान्तयोगिनः तेनाहं निगृहीतोऽस्मि भवता भूरि कर्मणा बद्धश्च वारुणैः पाशैर्नातिव्रीडेन च व्यथे पितामहो मे भवदीयसम्मतः प्रह्लादाविष्कृतसाधुवादः भवद्विपक्षेण विचित्रवैशसं सम्प्रापितस्त्वत्परमः स्वपित्रा किमात्ममानेन जहाति यं तथा किं रिक्तहारैः स्वजनाख्यदस्युभिः किं जायया संसृतिहेतुभूतया मर्त्यस्य गेहैः किमिहायुषो व्ययः। इत्थं स निश्चित्य पितामहो महान् अगाधबोधो भवतः पादपद्मं ध्रुवं प्रपेदे यकुतो भयं जनात् भीतस्वपक्षक्षपणस्य सत्तमः अथाहमप्यात्मरिपोस्तवान्तिकं दैवेन नीतः प्रसभं त्याजितश्रीः इदं कृतान्तान्तिकवर्तिजीवितं यया ध्रुवं स्तब्धमतिर्न बध्यते। श्रीशुक उवाच। तस्येत्थं भाषमाणस्य प्रह्लादो भगवत्प्रियः आजगाम कुरुश्रेष्ठ राकापतिरिवोत्थितः तमिन्द्रसेनः स्वपितामहं श्रिया विराजमानं नलिनायते क्षणं तमिन्द्रसेनः स्वपितामहं श्रिया विराजमानं नलिनायते क्षणं प्रांशुं पिशङ्गाम्बरमञ्जनत्रिशं प्रलम्ब बाहुं शुभघर्षभमैक्षत ननाम मूर्ध्ना श्रुविलोललोचनः सव्रीडनीचीनमुखो बभूवः स तत्र हासीनमुद्वीक्ष्य सत्पतिं हरिं सुनन्दाद्यनुगैरुपासितम् उपेत्य भूमौ शिरसा महामना ननाम मूर्ध्ना पुलकाश्रुविक्लवः। प्रह्लाद उवाच। त्वयैवं दत्तं परमेन्द्रमूर्जितं ऋतं तदेवाद्य तथैव शोभनं मन्ये महानस्य कृतो ह्यनुग्रहो विभ्रंशितो यच्छ्रियात्ममोहनात् यया हि विद्वानपि मुह्यते यतस्तत्को विचष्टे गतिमात्मनो यथा
नमस्ते जगदीश्वराय वै नारायणायाखिललोकसाक्षिणे। श्रीशुक उवाच तस्यानुशृण्वतो राजन् प्रह्लादस्य कृताञ्जलेः। हिरण्यगर्भो भगवान् उवाच मधुसूदनं बद्धं वीक्ष्य पतिं साध्वी तत्पत्नी भयविह्वला प्राञ्जलिः प्रणतोपेन्द्रं बभाषे वाङ्मुखी नृप। श्रीविन्ध्यावलीरुवाच क्रीडार्थमात्मनेदं त्रिजगत्कृतं ते स्वाम्यं तु तत्र कुधियो परैष कुर्युः। कर्तुः प्रभोस्तव किमस्यत आवहन्ति त्यक्तर्यस्त्वदवलोपितकर्तृवादाः। ब्रह्मोवाच भूतभावन भूतेश देवदेव जगन्मय मुञ्चैनमृत सर्वस्वं नायमर्हति निग्रहम्। कृष्णातेनेन दत्ता भूलोकाः कर्मार्जितास्ये निवेदितं च सर्वस्वम् आत्मा विक्लव निवेदितं च सर्वस्वम् आत्मा विक्लवया धिया। यत्पादयोरषटति सलिलं प्रदाय दुर्वाङ्कुरैरपि विधाय सतीं सपर्याम् अप्युत्तमां गतिमसौ भजते त्रिलोकीं। दाश्वानविक्लवमनाः कथमार्तिमृच्छेत्। श्रीभगवानुवाच ब्रह्मन् यमनुगृह्णामि तद्विषो विधुनोम्यहं। यन्मदः पुरुषस्तब्धो लोकं मां चावमन्यते। यदा कदाचित् जीवात्मा संसरन् निजकर्मभिः नानायोनिष्वनिशोऽयं पौरुषीं गतिमाव्रजेत्। जन्म कर्म वयो रूप विश्वैश्वर्य धनादिभिः यद्यस्य न भवेत् स्तम्भस्तत्रायं मदनुग्रहः। मानस्तम्भनिमित्तानां जन्मादीनां समन्ततः सर्वश्रेयः प्रतीपानां यन्त मुह्यन्न मत्परः। एष दानवदैत्यानाम् अग्रणीः कीर्तिवर्धनः। अजैषीदजयां मायां सीदन्नपि न मुह्यति। क्षीणरिक्तश्च्युतस्थानात् क्षिप्तो बद्धश्च शत्रुभिः ज्ञातिभिश्च परित्यक्तो यातनामनुयापितः। गुरुणा भर्त्सितः शप्तो जहौ सत्य न सुव्रतः। छलैरुक्तो मया धर्मो नायं त्यजति सत्यवाक्। एष मे प्रापितः स्थानं दुष्प्रापममरैरपि। सावर्णेरन्तरस्यायं भवितेन्द्रो मदाश्रयः। तावत् सुतलमध्यास्तां विश्वकर्मा विनिर्मितं। यदादयो व्याधयश्च क्लमस्तन्द्रा पराभवः नोपसर्गा निवसतां संभवन्ति ममेक्षया। इंद्रसेन महाराज याहि भो भद्रमस्तु ते। सुतलं स्वर्गिभिः प्रार्थ्यं ज्ञातिभिः परिवारितः। न त्वामपि भविष्यन्ति लोकेशा किमुतापरे। त्वच्छासनातिगान् दैत्यांश्चक्रं मे सूदयिष्यति। रक्षिष्ये सर्वतोऽहं त्वां सानुगं सपरिच्छदं। सदा सन्निहितं वीर तत्र मां द्रक्ष्यते भवान्। तत्र दानवदैत्यानां संघाते भावासुरः दृष्ट्वा मदनुभावं वै सद्य कुण्ठो विनङ्क्ष्यति। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे बलिवामनसंवादो नाम द्वाविंशोऽध्यायः।
શ્રી કૃષ્ણાર્પણમસ્તુ.